श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नीलाम्बरो नीलवपुः किरीटिकृतस्थितस्तकरोदनुष्मान् चतुर्भुजः सूर्यसतप्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ॐ श्रीशनैश्चर पातु पालमे सूर्यानन्दनः नेत्रछायात्मजः पातु पातकर्णो यमानुजः नासां वैव सदपातु मुखं मे भास्करः सदः स्निग्धकण्ठश्च मे कण्ठभुजो पातु महाभुजः स्कन्दो पातु शनैश्चरकरो पातु शुभप्रदः वक्षपातु यमाभ्राता कुक्षिं पातस्थितः नाभिं ग्रहपातिं पातु मन्दः पातु कटिं तथा ऊरु मां तकः पातु यमो जानुयुगं तदः पादो मन्दगतिः पातु सर्वाङ्गपातु विप्पलाः अंगोपांगिनी सर्वाणि रक्षेण मे सूर्यानन्दनः इत्येतत्कवचं दिव्यं पठेत्। सूर्यसुतस्यः न तस्य जायते पेडप्रेतो भवति सूर्यः व्यजन्नद्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्थानो गतो वापि सुप्रीतस्थो सदाशिनिः अष्टमास्तो सूर्यसुते व्याये जन्म द्वितीयोगिकवचं पठेत् नित्यं न पेड जायते कच्वित्